नमस्ते प्रिय प्रेक्षकाः सम्प्रति वार्ताः श्रूयन्तां प्रवाचकः डॉक्टर मारार्जी। अमेरिका इरान् युद्धपश्चात्तले तैलसम्भरण वितरणविषये च आशङ्का मा अस्तु इति केन्द्रसर्वकारः प्रख्यापयति। हुर्मुस् सागररथ्यायां बन्धितायां सत्यां तद्बन्धनं भारतराष्ट्रस्य तैलविषये न बाधकं भविष्यति इति केन्द्रसर्वकारः। गल्फ् राष्ट्राणि विना इतरेभ्यः राष्ट्रेभ्यः अपि तैलसम्पादनस्य मार्गाणि च केन्द्रसर्वकारः आविष्करोति। पेट्रोलियम् उल्पन्नानि अभिभाव्य LNG, LPG प्रभृतीनां ग्यास् उल्पन्नानां च दौर्लभ्यं राष्ट्रे न अस्ति इति केन्द्रसर्वकारः प्रस्तौत्। अधुना भारतराष्ट्रे आहत्य तैलानां सार्धशतमितानाम् आगमनं हुर्मुस् सागररथ्याद्वारा एव भवति। अतीतवर्षादपेक्षया अस्मिन् वित्तवर्षे प्रतिरोध आयव्ययपत्रके 10% वर्धाप्य चैनीस् भरणनेतृत्वम् अतीतवर्षात् $25 बिलियन् अभिभाव्य 75,200 बिलियन् एव प्रतिरोधसंविधानार्थं व्ययीकरिष्यति। अमेरिका राष्ट्रस्य पश्चात् प्रतिरोधसंविधाने प्रतिरोधव्यये च तिष्ठन्तं चैनाराष्ट्रं प्रतिवर्षं प्रतिरोधमेखलायां वर्धितधनव्ययमेव करोति। विमानवाहिनीनौकाः, नूतननाविकनौकाः, आधुनिकव्योमयानानाम् अत्यन्तं द्रुतगति निर्माणं, बृहद्रूपेण सैनिकनवीकरणपद्धत्यश्च पाश्चात्यलोकाः संशयदृष्ट्या एव निरीक्षन्ते। धन्यवादः।